ನಾನು ಆಶಾ ಅಂಕಿತಾ ಕಶ್ಯಪ್ ಕಲಾಕಿರಣ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಇವತ್ತು ಭದ್ರಗಿರಿ ರಾಮದಾಸ ವಿರಚಿತ ರಾಮಚಂದ್ರ ಮಹಿತ ಮಂಗಲಂ ಹಾಡೋ ಪ್ರಯತ್ನವನ್ನು ಮಾಡ್ತೀನಿ ರಾಮಚಂದ್ರಾಯ ಜನಕ ರಾಜಜಾಮನೋಹರಾಯ ಮಾಮಕಾಭೀಷ್ಟದಾಯ ಮಹಿತ ಮಹಿತಮಂಗಳ रामचन्द्राय जामनोहराय मामकाभीष्टदाय महितमङ्गलम् कौसलेशाय मन्दहासदासपोषणाय वासवादिविनुतसद्वराय मङ्गलम् चारुमेघरूपाय चन्दनादिचर्चिताय हारकटकशोभिताय भूरिमङ्गलम् ललितरत्नकुण्डलाय तुलसीवनमालिकाय जलजसदृशदेहाय चारुमङ्गलम् देवकीसुपुत्राय सुपुत्राय देवदेवोत्तमाय गुरुवराय, भव्यमङ्गलम् पुण्डरीकाक्षाय पूर्णचन्द्रवदनाय अण्डजावाहनाय अतुलमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुमुखचित्तकामिताय शुभ्रमङ्गलम् रामदासमृदुलहृदयतामरसनिवासाय स्वामिभद्रगिरिवराय सर्वमङ्गलम् रामचन्द्राय जनकराजजामनोहराय मामकाभीष्टदाय महितमङ्गलं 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 धन्यवाद